अथ षष्टितमः सर्गः। वृषमाव्रजमानस्य तस्याधो वामलोचनम् प्रास्फुरच्चास्खलद्रामो वेपथुश्चास्य जायते उपालक्ष्य निमित्तानि सोऽशुभानि मुहुर्मुहुः अपि क्षेमम् तु सीताया इति वैव्याजहारः त्वरमाणो जगामाथ सीता दर्शनलालसः शून्यमावसथम् दृष्ट्वा बभूवोद्विग्नमानसः उद्भ्रमन्निव वेगेन विक्षिपन् रघुनन्दनः तत्र तत्रोजस्थानमभिवीक्ष्य समन्ततः ददर्श पर्णशालाम् च सीतया रहिताम् तदा श्रिया विरहिताम् ध्वस्ताम् हेमन्ते पद्मिनीमिव रुदन्तमिव वृक्षैश्च ग्लानपुष्पमृगद्विजम् श्रिया विहीनम् विध्वस्तम् सन्त्यक्तम् वनदैवतैः विप्रकीर्णाजिनकुशम् विप्रविद्धबृसीकटम् दृष्ट्वा शून्योटचस्थानम् विललाप पुनः पुनः हृता मृता वा नष्टा वा भक्षिता वा भविष्यति निलीनाप्यथवा भीरुरथवा वनमाश्रिता गता विचेतुम् पुष्पाणि फलान्यपि च वा पुनः अथवा पद्मिनीम् याता जलार्थम् वा नदीम् गता यत्नान् मृगयमाणस्तु नाससादवने प्रिया शोकरक्ते क्षणः श्रीमानुन्मत्त इव लक्ष्यते वृक्षाद्वृक्षम् प्रधावन् स गिरींश्चापि नदीनदम् बभ्राम विलपन् रामः शोकपङ्कार्णवप्लुतः अस्ति कच्चित् त्वया दृष्टा सा कदम्ब प्रिया प्रिया कदम्ब यदि जानीषे शंस सीताम् शुभाननाम् स्निग्धपल्लवसङ्काशाम् पीतकौशेयवासिनीम् शंसस्व यदि सा दृष्टा बिल्वोपमस्तनी अथवार्जुन शंसत्वम् प्रियाम् तामर्जुनप्रियाम् जनकस्य सुता तन्वी यदि जीवति वा न वा ककुभः ककुभोरुम् ताम् व्यक्तम् जानाति मैथिलीम् लतापल्लवपुष्पाढ्यो भाति ह्येष वनस्पतिः भ्रमरैरुपगीतश्च यथा द्रुमवरोह्यसि एष व्यक्तम् विजानाति तिलकस्तिलकप्रियाम् अशोकशोकापनुदशोकोपहतचेतनम् त्वन्नामानम् कुरु क्षिप्रम् प्रिया सन्दर्शनेन माम् यदि तालत्वया दृष्टा पक्वतालोपमस्तनी कथयस्व वरारोहाम् कारुण्यम् यदि ते मयि यदि दृष्टा त्वया जम्बोजाम्बूनदसमप्रभा प्रियाम् यदि विजानासि निःशङ्क कथयस्व मे अहो त्वम् कर्णिकाराद्य पुष्पितः शोभसे भृशम् कर्णिकारप्रियाम् साध्वीम् शंस दृष्टा यदि प्रिया चूतनीपमहासालान् पनसान् कुरवान्धवान् दाडिमानपि तान् गत्वा दृष्ट्वा रामो महायशाः बकुलानथ पुन्नागाम् शन्दनान् केतकांस्तथा पृच्छन् रामो वने भ्रान्त उन्मत्त इव लक्ष्यते अथवा मृगशावाक्षीम् मृगजानासि मैथिलीम् मृगविप्रेक्षणीकान्ता मृगीभिः सहिता भवेत् गजसा गजनासोरुर्यदि दृष्टा त्वया भवेत् ताम् मन्ये विदिताम् तुभ्यमाख्याहि वरवारणा शार्दूल यदि सा दृष्टा प्रिया चन्द्रनिभानना मैथिली मम विस्रब्धः कथयस्व न ते भयम् किम् धावसि प्रिये नूनम् दृष्टासि कमले क्षणे वृक्षैराच्छाद्य चात्मानम् किम् मान्न प्रतिभाषसे तिष्ठ तिष्ठ वरारोहेण तेऽस्ति करुणामयी नात्यर्थम् हास्यशीलासि किमर्थम् मामुपेक्षसे पीतकौशेयकेनासि सूचिता वरवर्णिनी धावन्त्यपि मया दृष्टा तिष्ठ यद्यस्ति सौहृदम् नैव सा नूनमथवा हिंसिता चारुहासिनी कृच्छम् प्राप्तम् न माम् नूनम् यथोपेक्षितुमर्हति व्यक्तम् सा भक्षिता बाला राक्षसैः पिशिता शनैः विभज्याङ्गानि सर्वाणि मया विरहिता प्रिया नूनम् तच्छुभदन्तोष्ठम् सुनासम् शुभकुण्डलम्
पूर्णचन्द्रनिभम् ग्रस्तम् मुखम् निष्प्रभताङ्गतम् सा हि चम्पकवर्णाभा ग्रीवाग्रैवेयकोचिता कोमला विलपन्त्यास्तु कान्ताया भक्षिता शुभा नूनम् विक्षिप्यमाणौ तौ बाहू पल्लवकोमलौ भक्षितौ वेपमानाग्रौ सहस्ताभरणाङ्गदौ मया विरहिता बाला रक्षसाम् भक्षणाय वै सार्थेनेव परित्यक्ता भक्षिता बहुबान्धवा हा लक्ष्मण महाबाहो पश्यसे त्वम् प्रियाम् क्वचित् हा प्रिये क्व गता भद्रे हासीतेति पुनः पुनः इत्येवम् विलपन् रामः परिधावन् वनाद्वनम् क्वचिदुद्भ्रमते वेगात् क्वचिद्विभ्रमते बलात् क्वचिन्मत्त इवाभाति कान्तान्वेषण तत्परः सवनानि नदीः शैलान् गिरिप्रस्रवणानि च काननानि च वेगेन भ्रमत्यपरिसंस्थितः तदा स गत्वा विपुलम् महद्वनम् परीत्य सर्वम् त्वथ मैथिलीम् प्रति अनिष्ठिताशः स चकारमार्गणे पुनः प्रियायाः परमम् परिश्रमम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 6तमः सर्गः।